वर्णनामात् संघानां रसानां छंदसामपि मंगलानां च कर्तारो वंदे वाणी विनायक। भगवान गणपति को बारंबार प्रणाम, शिव जी को बारंबार प्रणाम, वासुदेव को बारंबार प्रणाम, माँ जगत जननी माँ रिद्धि सिद्धि को बारंबार प्रणाम। ये माता रिद्धि सिद्धि दसों दिशाओं से सिद्धमाला की रक्षा करें एवं इसका संपूर्ण फल मुझे प्रदान करें। रिद्धि सिद्धि। मेरा कल्याण करें। समझ जगत के अधिष्ठाता, समझ जगत के पालनहार श्री वासुदेव को बारंबार प्रणाम। हे वासुदेव, मेरे जीवन में प्रगति लाए, उन्नति लाए, धन वैभव ऐश्वर्य और आपके प्रति लगाव हमेशा बनाए। हे वासुदेव, दसों दिशाओं से इस बीज माला की रक्षा करें एवं इसका संपूर्ण फल मुझे प्रदान करें। नमो भगवते वासुदेव, नमो भगवते वासुदेव। पश्चात बीज माला को पहन ले और सारे मंत्रों की शक्ति को अपने अंदर समाहित करें। हे माँ जगत जननी, मेरा कल्याण करें। हे मातृ शक्ति, आपको प्रणाम। समझ जगत की अधिष्ठात्री मानव दुर्गा माँ दश महाविद्या की जय हो। हे देवी, आप मेरा कल्याण करें। हे माता, आप मेरा कल्याण। बड़े पवित्र मन से माता के सिद्ध कुंजिका स्त्रोत का पाठ करेंगे दुर्गा सप्तशती पुस्तक से। सिद्ध कुंजिका स्त्रोत करने वाले मनुष्य को जीवन में हर चीज़ें प्राप्त होती है। ध्यान से सुनिए। सिद्ध कुंजिका स्त्रोतम श्री उवाच देवी प्रयच्छामि कुंजिका स्त्रोतमुत्तमं ये मन प्रभावेन चंडिका पशुभो भवेत्। न कवचम नार्गला स्रोतम कीलकम न रहस्यकम न सप्तम नापि ध्यानं च न्यासो च वाचनं। कुंजिका पाठ मात्रेण दुर्गा पाठ फलं लभेत ते गुहन्तरं देवी देवानामपि दुर्लभं। गोपनीयं प्रयत्नेन शेनुरी पार्वती मरणं मोहनं वश्यं स्त्रं उच्चाटनादिकं। पाठमात्रेण संसिध्येत् कुंजिका स्त्रोतमुत्तमम्। ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे ओम ग्लौं हुं क्लीं जुं स ज्वाले ज्वाले ज्वल ज्वल प्रज्वल प्रज्वल ऐं क्लीं चामुण्डाय विच्चे ज्वल हंस लं छं फट् स्वाहा। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनी नमः कैटीभारिण्ये नमस्ते महिषामर्दिनी नमस्ते शुभ्भन्त्रे च निशुम्भासुरघातिनी। जागृतं हि महादेवी जपं सिद्धं कुरुष्व मे। अहंकारी शिष्टरूपाय हिंकारी प्रतिपालिका क्लींकारी कामरूपिण्ये बीजरूपे नमस्तुते। चामुण्डा चण्डघाती जयकारी वरदायिनी विचे चाभयदा नित्यं नमस्ते मंत्ररूपिणीं धाम धीं धूं दुर्जटे पत्नी बाम भीं बुं पागदीश्वरी। क्रां क्रीं क्रूं कालिका देवी शां क्षीं क्षुं मे शुभं कुरु। हुं ओंकार रूपिण्ये झं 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 नादिनी ब्रां ब्रीं ब्रूं भैरवी भद्रे भवानी ते नमो नमः। हं कं झं टं तं पं यं शं विं गुं यं विं हं झं द्विजाग्रं त्रुटे त्रुटे दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं हुं खेचरी तथा शां शं शो सप्तदिव्य मंत्र सिद्धं कुरु मे। इदं तु कुञ्जिका श्रुतं मंत्र जागृत हेतवे भक्तिने उदातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हिनां सप्तशतीं पठेत् न तस्य जायते सिद्धिरन्यरोदनं यथा। हे माँ मेरा कल्याण करें। अब अर्थ समझते हैं। भगवान शंकर जी ने पार्वती जी से कहा कि हे देवी, मैं इस उत्तम कुंजिका स्त्रोत का वर्णन करता हूँ, जिस कुंजिका मंत्र के प्रभाव से ही चंडी अर्थात दुर्गा पाठ का पूर्ण फल प्राप्त होता है। कवच, अर्गला, कीलक और तीनों रहस्य, देवी सूक्त, रात्रि सूक्त, प्रथम मध्यम उत्तम चरित के ध्यान न्यास पूजन आदि जो कि दुर्गा सप्तशती पाठ के लिए अत्यावश्यक हैं, ये सभी केवल कुंजिका स्रोत के पाठ मात्र से ही दुर्गा सप्तशती पाठ का फल प्राप्त होता है। हे देवी, यह कुंजिका स्रोत अत्यंत गोपनीय और देवताओं के लिए भी दुर्लभ है। अतः हे पार्वती, अपने गुप्तांग के समान इसे गुप्त ही रखना चाहिए। इस कुंजिका स्रोत के पाठ मात्र से ही मारण, मोहन, वशीकरण, स्तंभन तथा उच्चाटन आदि सभी कार्य सिद्ध होते हैं। शिव स्वरूपिणी, मधु कैटभ नाशिनी, महिषासुर घातिनी और शुंभ निशुंभ नामक दैत्य को नष्ट करने वाली आपको नमस्कार। हे महादेवी, आप मेरे जप को सिद्ध करें। आप अहंग रूप से जगत की उत्पत्ति, हिंग रूप से पालन, क्लीम रूप से संहार करने वाली, चामुंडा रूप से चंडमुंड नामक दैत्य का वध करने वाली, यह स्वरूप से भक्तों को अभिष्ट वर देने वाली तथा विच्छे रूप से भय प्रदान करने वाली, नरवाण मंत्र स्वरूप वाली हे जगदम्बा, आपको नमस्कार है। धांग धींग धूंग स्वरूप धुर्जटी शंकर की पत्नी, वांग वीं मूंग स्वरूप वाग वाणी के धीश्वरी सरस्वती, क्रांग क्रीं क्रूं रूपिणी कालिका, शांग सिंह शु स्वरूपिणी शांति देवी मेरा कल्याण करे। हुं हुं स्वरूप वाली हुंकार रूपिणी देवी, जम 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 रूपिणी जम्बनादिनी देवी तथा भ्राम भ्रीम भ्रूम स्वरूप वाली भैरवी भद्रा तथा भवानी आपको बारंबार नमस्कार है। पाम पिम पुम स्वरूपिणी पार्वती पूर्णा, खांग किंग खोम रूपिणी खेचरी तथा सांग सिंह सो स्वरूप वाली दुर्गा सप्तशती के समस्त मंत्रों की सिद्धि हे देवी मुझे प्राप्त हो, हे माँ मुझे प्राप्त हो। फलश्रुति है सिद्ध कुंजिका स्रोत की, ध्यान से सुने। इस कुंजिका स्रोत के पाठ मात्र से ही दुर्गा सप्तशती के समस्त मंत्र सिद्ध होते हैं। हे पार्वती, इस गुप्त स्रोत का रहस्य नास्तिक अर्थात शास्त्र में श्रद्धालु जनों के लिए नहीं बताना चाहिए। हे देवी, जो इस कुंजिका स्रोत के पाठ बिना दुर्गा सप्तशती का पाठ करता है, उसे अरण्य अर्थात जंगल में रोदन के समान सिद्धि प्राप्त नहीं होती, अर्थात उसका सप्तशती पाठ व्यर्थ होता है। इसलिए जब भी दुर्गा सप्तशती पुस्तक पढ़ें तो सिद्ध कुंजिका स्रोत जरूर से पढ़ें और माता का क्षमा याचना स्रोत भी करें। दुर्गा द्वात्रिंशत् नाम माला, दुर्गा जी के 32 नाम। एक बार ब्रह्मा जी और सभी देवताओं ने मिलकर भगवती की उपासना की। भगवती प्रसन्न हुई। भगवती ने कहा कि हे देवताओं, मैं प्रसन्न हूँ, आप इच्छित वर मांगिए। सभी देवताओं ने एक स्वर में कहा कि हे भगवती, आपने शुंभ निशुंभ महिषासुर जैसे राक्षसों का वध करके संसार का कल्याण किया है, लेकिन फिर भी जगत के कल्याण के लिए आपको ऐसा मार्ग बताएं जिससे मानव जाति का कल्याण हो। भगवती ने प्रसन्नतापूर्वक कहा कि हे देवताओं, जो भी मेरे 32 नामों को रोज लेता है, उसके सर्व कार्य सर्वार्थ सिद्धियों खुलते हैं, उसके सभी मन की इच्छाओं को मैं स्वयं पूर्ण कर देती हूँ। वो विश्व विजेता होता है। वो जो भी मन में संकल्प लेगा या मुझे जो भी उचित लगेगा उसके प्रति मैं उसको उस तरीके से फल दूँगी। अतः हे देवताओं, मेरे उन 32 नामों को सुनो, ध्यान से सुनिए। दुर्गा दुर्गर्त शमनी, दुर्गा पद विनिवारणी, दुर्गमच्छेदिनी, दुर्ग साधनी, दुर्गनाशिनी, दुर्गतो द्वारणी, दुर्ग निहंत्री, दुर्गमापहा, दुर्गम ज्ञानदा, दुर्ग दैत्य लोक दवानला, दुर्गमा दुर्गमालोका, दुर्गमात्म स्वरूपिणी, दुर्ग मार्गप्रदा, दुर्गम विद्या, दुर्गमाश्रिता, दुर्गम ज्ञान संस्थाना, दुर्गम ध्यान भाषिनी, दुर्गमोहा, दुर्गमगा, दुर्गमात स्वरूपिणी, दुर्गमासुर हंत्री, दुर्गमायुधारिणी, दुर्गमांगी, दुर्गमता, दुर्गमया, दुर्गमेश्वरी, दुर्ग भीमा, दुर्ग भामा, दुर्गभा, दुर्गतारिणी, नामावली मीमाम यस्तु दुर्गा या मम मानव पठेत सर्वभयान मुक्तो भविष्यति न संशय। जो भी इन 32 नामों को पढ़ता है भविष्य में कभी उसको भय नहीं व्याप्त होगा। ये इसका मतलब है कि पठेत सर्वभयान मुक्तो भविष्यति न संशय, भविष्य में कभी भी भय नहीं होगा उसको। सभी लोग ध्यानपूर्वक माँ के इन मंत्रों को आत्मसात करें और पढ़ें और आपका कल्याण होगा। भगवती आप पर माता आप पे कृपा करेंगे। शिव जी, माता अन्नपूर्णेश्वरी, माता विंध्येश्वरी, सभी शक्तिपीठों को, सर्वस्व ब्रह्मांड की मातृशक्ति को बारंबार नमन। वासुदेव भगवान को बारंबार नमन है, श्री राम को नमन है, सभी देवी देव देवताओं को बारंबार नमन है। हे माँ मेरा कल्याण करे, हे माँ मेरा कल्याण करे, हे माँ मेरा कल्याण करे, हे माँ मुझ पर कृपा करें। बराबर देखते रहिएगा ब्लॉग। और काशी में हम कहते हैं जय श्री राम, जय माँ गंगा, नमः पार्वती पते, हर हर महादेव। तो माता पार्वती के ही सारे रूप हैं और शिव ही परम पिता है। बराबर अभ्यास करें, गृहस्थ मार्ग के सभी पूजा पाठ को देखते रहें। आप सभी का कल्याण हो। कल्याणमस्तु, कल्याणमस्तु, कल्याणमस्तु। यत्र विश्वेश्वर साक्षात् अन्नपूर्णा महेश्वरी भक्तानां अमृतं दातुं विराजयते कृपानिधि। कल्याणमस्तु।